संस्मरे नित्यं वेदवाणीं प्रवर्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरुवे नमः। हरिः ओं। माङ्गलानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। वशो मम आहमजानि गर्भधामा त्वमजासि गर्भधाम। अम्बे अम्बिकें बालिके नमः नयति कश्चन शस्यशोकाः सुभद्रिकां तां बेलवासिनीं मा गायत्री दुष्टं जगत्या दुष्टपान्त्या सह प्रियदुष्णिया कल्पशोचि भीषाम्यं दुध्वा द्विपदा चतुर्पदा त्रिपदा चतुर्पदा छन्दः छन्दः शोचे भीषाम्यं दुध्वा सा स्तोमाः सा छन्दस आवृतः सा ब्रह्मारिकया सप्तदेव्याः पूर्वे खां कान्था मुनिधीर अन्वलभिरेरथि नरस्मेन्न ओं जागृतो दूरमुदयति दैवं तद्वदैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकां तन्मे मनः शिवसङ्कल्पमस्तु। येन कर्माण्यपशो मणिकिणे जिने कृण्वन् त्रिपेदते कुदीराः जदपूर्वं चक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। यज्ञनमोचेतो धृतस्य ज्योतिरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु। जेनेदाम्बोदां भुवनां भव्यपरिपवृति ममृते सर्वां मा जेन दशते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु। यस्मिन् ऋचः सामजो मुखि यस्मिन् प्रतिष्ठिता रथना भवीरा यस्मिन् चित्रगुं सर्वां मोतां प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु। सुखारथिरस्वा निभजन् मनुष्याने नीयते तत्प्रतिष्ठां जगजीरां जविष्ठां तन्मे मनः शिवसङ्कल्पमस्तु। हरिः ओम्।